शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनं भजत् भसितोन्धूलनविधिम्। अविद्यानामन्तस्तिमिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंशामुररिवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरामेत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणो। हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेख्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुपौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्त समन्तो मलयमरुदायो धनरथः। तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वनत्काञ्चीधाम करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे निपोपवनवत् चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिजन चिदानन्दलहरीं। महीं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः। विंशद्वसुदलकलाशत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणा परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः।
यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलविस्रस्तसिचयाः हठात् रुच्यत्काञ्च्यो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसमधिक पञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिक पञ्चाशदनिले दिवि विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये उपरितव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मदितयः कवीन्द्राणां चेत कमलवनबालातपरुचिं भजन्ते ये सन्त कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वासिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महता भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः भवन्त्यस्यत्रस्यद्वनहरिण शालीननयनाः सौर्वस्यावस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां स सद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपकमलानां तव कलां महापद्माटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमानन्दलहरीं भवानि त्वं दयता वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळन्ते पाणियुगल मगराजन्यतनये न केशामाधत्ते कुसुमसरकोदण्डकुतुकं तिरश्चीलो यत्र श्रवणपथ उल्लङ्घ्य विलसन् अपाङ्ग व्यासङ्गो दिशति शरसन्ध्यानधिशनां स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरद मक्केन्दुचरणं महावीरो मार प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौसलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलित शिरसः कुण्डलघनो झणत्कारैस्तारैः प्रतिवचन् माचष्टयुवते
सर्नासावंस स्तुहिनगिरिवंशध्वजपटि त्वदीयो निदीय फलतु फलमस्माकमुचितं महत्यन्तर्मुक्ताः शिशिरक विश्वासगलितं समुद्राय तासां बहिरपि समुक्ताः मणिधर प्रकृत्या रक्तायास्तव सुदग्धं तच्चदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागाधरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदन् चन्द्रस्य पिबतां चकोराणामासीदतिरसतया चञ्चुजडिमा रमृतलहरीरामरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशङ्काञ्चिकधिया अविश्रान्तं मध्युर्गुणगणकथा मे जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति यदग्रासीनायाः प्रतिकर्षगच्छच्छैव सरस्वत्यां रणे जित्वा निवृत्तैः ईशाखेन्द्रोपेन्द्रैः चेशिभिषत् कर्पूरशकलाः विलीयन्ते मातस्तव वदन ताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरबलपित तन्त्रीकलरवां निजां वीणां वाणि निचुलयति चोलेन निभृतम् वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुर्वृन्तं गिरिसुते कदङ्कारं रोमस्तव चुबुक् मौपम्यरहितं भुजाश्लेषान्नित्यं पुरदमयितु कण्टकवते तव ग्रीवाधत्ते मुखकमलनालश्रियमिय स्वतः श्वेता काला गुरुबहुलजम्बालमलिना मृणालीलादित्यं वहति यदधो हारलतिका भुजरेखास्ति श्रुतितमकगीतैकनिपुले विवाहज्ञानत्त प्रगुणगुणसंख्या प्रतिभुवा विराजन्ते नानाविधमधुररागातरभुवां त्रयाणां कामानां सीमानैवते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सन्त्रस्यन् प्रथममधनादन्धकरिपोः चतुर्णा शीर्षाणा सममभयहस्तार्पणधिया नखानामुद्यूतैर्नवनलिन् रागं न्यसतां कराणान्ते कान्तिं कथयामः कथमुमे कयाचिद्वा साम्य भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचनं समन्दे विस्कन्द विपवदन् पीतं स्तनयुगं तवेगं नखेदं हरतु सततं प्रश्नुतमुखं यदा लोक्या शङ्काकुलि हृदयो हासजनकः स्वकुम्भौ हेरम्ब परिभृशति हस्तेन झटिति अमूते वक्षोजावमुतरस्माणिक्यकुतुपौ न सन्देहस्पन्दो नवपतिपताके तौ तौ यस्मादविदितमधुसङ्गरसितौ कुमारावज्जापि हस्तम्बे रमलं च कुम्भप्रकृतिभिः स
समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचा भोगो बिम्बाधररुचिभिरन्तस्य वलितां प्रतापव्यामिश्रा पुरदमयितु कीर्तिमिवति तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडसि आस्वाद्यतवयत् कवीनां प्रौढानामजि कमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढे नवपुषा गभीरे तेनाभीसरस्कृतसङ्गो मनसिजः समुत्तस्थौ तस्मादचलतनये धूमरतिका जनस्तां जानीते तव जननि रोमावलिरिति येदे तत्कालिन्दे तनुतरङ्गाकृतिशिवे पृसे मध्ये किञ्चिज्जलं तव यद्भाति सुधेया विमर्दादन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं यो प्रणिसनिवनाभिं शिरो गङ्गावर्तस्तनं कुलरोमावलिलता कलावालं कुन्दं कुसुमशरतेजो लौजः रतेर्लीलागारं किमपि तव नाभिर्निरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरे मध्यमजुषो नमन्मूर्तेर्नारीतिलकशनकै स्तुच्यतैव चिरन्ते मध्यस्य कृतितटिनी तीरकरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पा सविगुरौ कषन्तौ दुर्मूले कनककलशामौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवि त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपति पार्वती निजात् नितम्बानाचिद्य त्वयि हरणरूपेण निदले अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं निगम्भप्राभारस्तरयति लघुत्वं नयति च परीन्द्राणां कुन्दान् कनककदलीकाण्डपटलीं उभाभ्यामुरुभ्याम् उभयमपि निर्जित्य भवति सुहृत्ताभ्यां पत्युप्रणति कठिनाभ्यां गिरिसुते विधिग्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविसिको बाढमकृता यदग्रे दृश्यन्ते पादयुगले नखाग्रचर्मान् सुरमकुटशानैकनिशिता श्रुतीनां मूर्धानो ददति तव यो शेखरतया ममाप्येतौ मातः शिरसि दयया देवि चरणौ ययोः पाद्यं पादः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनाम् ईशान प्रमथवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमद वैलक्ष्यनमितं ललाटे भक्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणै किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरो निशायां निद्राणां निशिचर्मभागे च विसरो वरं लक्ष्मीपात्रं श्रीमति सुजन्तौ समयिनां सरोजं त्वत्पादौ जयतश्चित्रमिह किं
पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सर्वे कठिनकमलीतत्पदतुलां कथं वा पाणिभ्यामुपयमनकाले प्रविरा यदा धायन्यस्तं दृशलिलयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशिभिः तरूणां दिव्यानां हसतैव ते चण्डीचरणौ फलानि स्वस्येभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिसमन्हाय ददतौ ददाने दीनेभ्यः श्रियमनिसमासानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवकसुभगे यातु चरणे विमज्जन्मज्जीवकरणचरणैः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षा सुभगमणिमञ्जीररणितत् चलादाचक्षाण चरणकमलं चारुचरि गतास्ते मञ्चत्वं गृहीणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाय कपटघटितप्रच्छदपटः तदीयानां वासां प्रतिफलनरागा शरीरे शृङ्गारो रसैव दृशाम्भोक्तिकुतुकम् अराणाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशापाचित्ते दृशदुपलशोभाविचरणे वृषं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिर्कर्पूरैर्मरकतकरण्डं विलिलितम् अतस्त्वद्भोगेन प्रतिदिनमिदं वित्तकुवरं विहिर्भूयो भूयो निवेदति नूनं तवके पुराराप्तेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा करलकरणानामसुलभा तथा ह्येते नीता शतमखमुखा सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरणिमाद्याभिरमरा कळत्रं वैधात्र कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे उचाभ्यामासङ्ग पुरवकतरोरप्यसुलभः गिरा माहुं देवी गृहिणीम् आगमविदो हरेः पत्नीं पद्मा हरसहचरीम् अद्रितनया तुरीया कापि त्वं नुरधिगमनिस्सीम महिमा महामाया विश्व भ्रमयसि परब्रह्ममहिषी कराकाले माता कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिम्ने जनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते दोर्णीमुखकमलताम्बूलरसः सरस्वत्या लक्ष्मी विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा क्षपितपशुपासयति करः परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकर नीराजनविधिः सुधासुतेश्चन्द्रोपलजल वैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाच्यां स्तुतिरियं निधे नित्यस्मेरे निरवधिगुणे नीतिनिपुणे निराधारज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतपदे निरातङ्के नित्ये
निगमय मदेयां स्तुतिमिमाम्